Your life. Yes. Hare Krishna. We are learning Gayatri Ramayanam. Today we will learn from the 12th verse onwards. All of you repeat after me. Vandhyaha Vandhyaha te te tu tu tapaha tapaha siddhaha siddhaha tapasaha tapasaha vita kalmashaha Vitakalmashaha prashtavyaha Prashtavyaha chapi Chapi sitayaha Sitayaha pravrittim Pravrittim vinaya Vinaya अन्वितैः Anvitaihi Translation देखेंगे. The Siddhas who are relentlessly immersed in severe penance are the most revered. They are sinless due to their extreme austerities. You can inquire them about the present situation of Sita courteously. हम श्लोक को ब्रेक करके सीखेंगे. वंदित व्यास्तत सिद्धाः Vandita Vyasa Siddhaha Tabasa. Listen carefully. I am telling slowly, so don't take your own speed. Carefully and nicely sing along with others. Vandita vyastata siddhaha Vandita tapasa vita kalmashaha प्रष्टव्या चापि सीतायाः प्रवृत्तिर्विनयान्वितैः वन्दितव्यास्तत सिद्धाः तपसा वीतकल्मषाः प्रष्टव्या चापि सीतायाः प्रवृत्तिर्विनयान्वितैः पूरा श्लोक. वन्दितव्यास्तत सिद्धाः तपसा वीतकल्मषाः प्रष्टव्या चापि सीतायाः प्रवृत्तिर्विनयान्वितैः अभी ट्यून में सीखेंगे हर पार्ट. वन्दितव्यास्तत सिद्धाः वन्दितव्यास्तत सिद्धाः तपसा वीतकल्मषाः तपसा वीतकल्मषाः प्रष्टव्या चापि सीतायाः
प्रष्टव्या चापि सीतायाः प्रस्तव्याचापि सीतायाः प्रवृत्तिर्विनयान्वितैः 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 वन्दितव्यास्ततः सिद्धाः तपसा वीतकल्मषाः वन्दितव्यास्ततः सिद्धाः तपसा वीतकल्मषाः प्रष्टव्या चापि सीतायाः प्रवृत्तिर्विनयान्वितैः प्रष्टव्या चापि सीतायाः प्रवृत्तिर्विनयान्वितैः वन्दितव्यास्ततः सिद्धाः तपसा वीतकल्मषाः प्रष्टव्या चापि सीतायाः प्रवृत्तिर्विनयान्वितैः वन्दितव्यास्ततः सिद्धाः तपसा वीतकल्मषाः प्रष्टव्या चापि सीतायाः प्रवृत्तिर्विनयान्वितैः सिद्धाः श्लोका नंबर 13 सहा निर्जित्य पुरीं लंकां श्रेष्ठां तां कामरूपिणीं विक्रमेण महातेजाः हनुमान् कपिसत्तमः There is a mistake in the shloka which needs to be corrected, even the original shloka. There are number. Now we will see the meaning, translation. Hanuman, splendid son of Lord Vayu, who is most brilliant and valorous, won over Lankini, who is the god of the marvelous city of Lanka, capable to assume any form at her own will. Now let us learn in the first in the prose mode. Sa nirjitya purim lankam. It is not Puri.
पूरीम नहीं है, पुरीम। पुरीम। स निर्जित्य पुरीम लंकाम निर्जित्य पुरीं लंकाम् श्रेष्ठां ताम कामरूपिणीम श्रेष्ठां कामरूपिणीं कामरूपिणी विक्रमेण महातेजा विक्रमेण महातेजा हनुमान कपिसत्तमः हनुमान् कपिसत्तमः स निर्जित्य पुरीं लंकां श्रेष्ठां तां कामरूपिणीम निर्जित्य पुरीं लंकाम् श्रेष्ठां कामरूपिणीम् विक्रमेण महातेजा हनुमान कपिसत्तमः विक्रमेण महातेजा हनुमान् कपिसत्तमः स निर्जित्य पुरीं लंकां श्रेष्ठां तां कामरूपिणीं विक्रमेण महातेजा हनुमान कपिसत्तमः विक्रमेण महातेज हनुमान् हनुमान पूरा सुन रहे नहीं, इसके लिए थोड़ा लोगों को डाउट आ रहा है या गलत भी कर रहे। लिसन प्रॉपरली एंड रिपीट। स निर्जित्य पुरीं लंकां स निर्जित्य पुरीं लंकां श्रेष्ठां तां कामरूपिणीं श्रेष्ठां तां कामरूपिणीं विक्रमेण महातेजा तेजः मैंने बताया क्या? हर बार तुम तेजः बोल रहे। विक्रमेण महातेजा हनुमान कपिसत्तमः हनुमान कपिसत्तमः स निर्जित्य पुरीं लंकां श्रेष्ठां तां कामरूपिणीं स निर्जित्य पुरीं लंकां श्रेष्ठां तां कामरूपिणीं विक्रमेण महातेजा हनुमान कपिसत्तमः विक्रमेण महातेजा हनुमान कपिसत्तमः स निर्जित्य पुरीं लंकां श्रेष्ठां तां कामरूपिणीं विक्रमेण महातेजा हनुमान कपिसत्तमः स निर्जित्य पुरीं लंकां
श्रेष्ठां तां कामरूपिणीं विक्रमेण महतेजा हनुमान् कपिसत्तमः निरीक्ष्य पुरीं लङ्कां तेजसां कामरूपिणीं विक्रमेण तेजा हनुमान् कपिसत्तमः. Next verse, we start with Gayatri Shlokas, Sundarakand se. So, Dhanyaha, Devaha, Sagandharvaha, Siddhaha, Cha Paramarshayaha. You can also pronounce as Paramarishayaha. Okay. Mama Pashyanti Ye Veeram Ramam Rajivalocanam. Translation: I saw Rama, who is my Lord, who has beautiful lotus eyes, who is worshipped by deities, Gandharvas, Siddhas, and Rishis. Dhanya Deva Sagandha Gandharvaha. Dhanya Deva Mataji, first portion दिख ही नहीं रहा है, and I cannot move the screen. अभी दिखा. Dhanya Deva Sagandharvaha. Siddhascha Paramarshayah. Siddhascha Paramarshayah. That is also correct. Mama Pashyanti Ye Veeram Ramam Rajivalocanam. Dhanya Devasa Gandharvaha Siddhascha Paramarshayah. Mama Pashyanti Ye Veeram Ramam Rajivalocanam. Dhanya Deva Sagandharvaha Siddhascha Paramarishayah. Mama Pashyanti Ye Veeram Ramam Rajivalocanam. Let us learn in the tune. Dhanya Deva Sagandharvaha. Dhanya Deva Sagandharvaha. Siddhascha Paramarishayah. Siddhascha Paramarishayah. Mama Pashyanti Ye Veeram. Mama Pashyanti Ye Veeram. Ramam Rajivalocanam.
रामं राजीवलोचनम् राजीवलोचनम् धन्या देवास गन्धर्वाः सिद्धाश्च परमऋषयः धन्या देवास गन्धर्वाः सिद्धाश्च परमर्षयः धन्या देवास गन्धर्वाः सिद्धाश्च परमऋषयः धन्या देवास गन्धर्वाः सिद्धाश्च परमर्षयः धन्या देवास गन्धर्वाः सिद्धाश्च परमऋषयः धन्या देवास गन्धर्वाः सिद्धाश्च परमर्षयः मम पश्यन्ति ये वीरं रामं राजीवलोचनम् मम पश्यन्ति ये वीरं रामराजीवलोचनम् मम पश्यन्ति ये वीरं रामं राजीवलोचनम् मम पश्यन्ति ये वीरं रामं राजीवलोचनम् धन्या देवास गन्धर्वाः सिद्धाश्च परमऋषयः मम पश्यन्ति ये वीरं रामं राजीवलोचनम् धन्या देवास गन्धर्वाः सिद्धाश्च परमर्षयः मम पश्यन्ति ये वीरं रामं राजीवलोचनम् धन्या देवास गन्धर्वाः सिद्धाश्च परमऋषयः मम पश्यन्ति ये वीरं रामं राजीवलोचनम् धन्या देवास गन्धर्वाः सिद्धाश्च परमर्षयः मम पश्यन्ति ये वीरं रामं राजीवलोचनम् Verse number 15. Mangala abhimuki tasya sa tada sita mahakapehe उपतस्ते विशालाक्षी प्रयता अव्यवाहनम। ट्रांसलेशन देखेंगे। विशालाक्षी द विमेन ऑफ, आपको पढ़ना नहीं है ट्रांसलेशन। Vishalakshi, the woman of all auspiciousness and propitious features, decided to bless Hanuman. After ritual wash, Shri prostrated and seated before Lord Agni and prayed. अभी 4 पार्ट में ब्रेक करके सीखेंगे। मंगलाभिमुखे तस्य सा तत् आसीन महाकपेः उपतस्थे विशालाक्षी प्रयता हव्यवाहनम्। मंगलाभिमुखी तस्य सा तदासीन महाकपेः।
उपतस्ते विशालाक्षी प्रयता हव्यवाहनम् उपतस्ते विशालाक्षी प्रयतः व्यवाहनम् मंगलाभिमुखे मुखी तस्य सा तद् आसीन महाकपेः मङ्गलाभिमुखी तस्य सततासीन् महाकपेः उपतस्ते विशालाक्षी प्रयता हव्यवाहनम् उपतस्ते विशालाक्षी प्रयता हव्यवाहनम् मंगलाभिमुखी तस्य तत् आसीन महाकपेः उपतस्ते विशालाक्षी प्रयता हव्यवाहनम् मङ्गलाभिमुखे तस्य उपतस्ते विशालाक्षी हव्यवाहनम् ट्यून में सीखेंगे। मंगलाभिमुखी तस्य मङ्गलाभिमुखी तस्य मंगलाभिमुखी तस्य मङ्गलाभिमुखी तस्य सा तद् आसीन महाकपेः सा तद् आसीन महाकपेः उपतस्ते विशालाक्षी उपतस्ते विशालाक्षी प्रयता हव्यवाहनम् प्रयता हव्यवाहनम् मंगलाभिमुखी तस्य सा तद् आसीन महाकपेः मंगलाभिमुखी तस्य सा तद् आसीन महाकपेः उपतस्ते विशालाक्षी प्रयता हव्यवाहनम् उपतस्ते विशालाक्षी प्रयता हव्यवाहनम् उपतस्ते विशालाक्षी प्रयता हव्यवाहनम् उपतस्ते विशालाक्षी प्रयता हव्यवाहनम् मंगलाभिमुखी तस्य सा तद् आसीन महाकपेः उपतस्ते विशालाक्षी प्रयता हव्यवाहनम् मङ्गलाभिमुखी तस्य सततासीन महाकपेः उपतस्ते विशालाक्षी हव्यवाहनम् मंगलाभिमुखी मुखी तस्य सा तद् आसीन महाकपेः उपतस्ते विशालाक्षी प्रयता हव्यवाहनम् मङ्गलाभिमुखी तस्य सततासीन हव्यवाहनम् आज सीखा हुआ श्लोक एक बार रिवीजन होगा 12 to 15, तो सब लोग ध्यान से सुनना। वन्दितव्यास्ततः सिद्धाः
तपसा वीतकल्मषाः प्रष्टव्या चापि सीतायाः प्रवृत्तिर्विनयान्वितैः स निर्जित्य पुरीं लङ्कां श्रेष्ठां तां कामरूपिणीं विक्रमेण महातेजा हनुमान कपिसत्तमः। अगला श्लोक सुंदरकांड से शुरू होता है। धन्या देवास गंधर्वाः सिद्धाश्च परमर्षयः मम पश्यन्ति ये वीरं रामं राजीवलोचनं मंगलाभिमुखी तस्य सा तद् आसीन्महाकपेः उपतस्ते विशालाक्षी प्रयताह्यवाहनम्। Repeat after me, all of you. Hare Krishna, Hare Krishna, Hare Krishna, Hare Krishna, Krishna Krishna, Hare Hare, Krishna Krishna, Hare Hare, Hare Rama, Hare Rama, Hare Rama, Hare Rama, Rama Rama, Hare Hare, Rama